एषः शुनकः अस्ति। एतस्य नाम अस्ति सोप्या। प्रतिदिनं प्रातः समये एक अंडा खादति। बहु प्रामाणिकः वर्तते। एषः मार्जारः। एतस्य नाम शोना। एषः अपि प्रतिदिनं एकम् अंडां खादति। एतयोः स्वास्थ्यम् अतीव सुन्दरं वर्तते। अति प्रामाणिकम् अपि वर्तते। लैपटॉप उपरि उपविश्य दुग्धं पिबति, अंडां खादति अपि। मम उपरि अतीव स्नेहं करोति, तथा च अहमपि एतयोः उपरि अतीव स्नेहं करोमि। स्नानमपि कुर्वन्ति, सप्ताहे एकवारं द्विवारं। निद्रामपि सम्यक्तया कुर्वन्ति। मम समीपे ये छात्राः आगच्छन्ति विशेषवर्गार्थं, ते सर्वे अपि एतयोः उपरि अतीव स्नेहं कुर्वन्ति। मनसा अहम् अतीव सन्तुष्टः अस्मि। शोना।